श्रे गुरुभ्यो नमः हरे सरस्वती नमस्तुभ्यं वरदे कामरूपिणी वैद्यारम्भं करिष्यामे चित्तर्भवतु मेच्छता चतुर्दस्य विद्याशूरमते या सरस्वती चाते वि कृपया मगं जिघ्वां चेत् श्री हयक्रीवशोस्त्रम् श्रीमान् वेङ्कटनाचार्यकविताज्ञकेशरी वेदान्ताचार्यवद्यो मे सन्निधत्तां सदाकृते ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयक्रीवं उपाष्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयक्रीवं उपाष्म स्वतः सिद्धं शोत्तस्फटिकमणिब्रूत् प्रतिपदम् सुधा च त्री शिबिर्युधिपुवनम् अनन्तै त्रय्यन्तैरनुविहिदहेशा हलहलम् कदा शेषा वद्यं हयवदनमि समारागः साम्नान् प्रतिपदं रसां तामयजुषाम् लयप्रत्यूहानां लहरि विधतेर्बोधचलतेः कदा दर्पशोप्यत्कथककुलकोलाहलबलं हर त्वं तवान्तं हयवदन हेशा हलहलह रञ्जन प्रज्ञा दृष्टेरञ्जनश्रीरपूर्वा वक्त्रीवेतान् पादुमे वाच वक्त्रा वागीशा क्या वासुदेवस्य मूर्तिः